नमस्ते देवदेवेश नमस्ते राक्षसान्तका नमस्ते वा न राधिशा नमस्ते वायुनन्दना नमस्त्रिमूर्तिवपुषे वेदवेद्याय ते नमः रेवानदीविहाराय सहस्रभुजधारिणी सहस्रवनितालोलकपिरूपाय कपिरूपायते नमा शताननवधार्धाय पञ्चाननधराय च सुवर्चला कलत्राय तस्मै हनुमते नमः कर्कटीवधवेलायां षाडननाधराय च सर्वलोकहितार्थाय वायुपुत्राय ते नमः रामाङ्कमुद्राधाराय ब्रह्मलोकनिवासिने विंशद्भुजसमेताय तस्मै रुद्रत्मने नमः सर्वस्वतन्त्रदेवाय नानायुधराय च दिव्यमङ्गलरूपाय हनुमद्ब्रह्मणे नमः दुर्दण्डिबन्धमोक्षाय कालनेमिहराय च मयि रावणविनाशाय वज्रदेहाय ते नमः सर्वलोकप्रपूर्णाय भक्तानां हृन्निवासिने आर्तानां रक्षणाय वेदविजायते नमा सर्वमन्त्रस्वरूपाय सृष्टिस्थित्यन्तहेतवे नानावन्नधरायास्तु पापनाशायते नमा गङ्गातीरे विप्रमुख्य कपिलानुग्रहेच्छया चतुर्भुजावताराय भविष्यद्ब्रह्मणे नमः कौपीनकटिसूत्राय दिव्यायज्ञोपवीतिने पीताम्बरधरायास्तु कालरूपायते नमा यज्ञकर्ते यज्ञभोक्त्रे नानाविद्याविहारिणि त्रिमूर्तितेजो वपुषे दिव्यरूपायते नमा कदलीफलहस्ताय हेयरम्भाविहारिणि भक्तोद्यानवसन्ताय सर्वभूतात्मने नमा वल्लरीर्ययुक्ताय सहस्रास्वरथाय च चतुराय नमो नमः पञ्चाशद्वर्णरूपाय सूक्ष्मरूपाय विष्णवे नरवानरवेशाय बहुरूपाय ते नमः लङ्किणी वधवेणाय मस्तादशभुजात्मने ध्वजदत्त प्रसन्नाय अग्निगर्भाय ते नमः पृष्ठोरोहविहाराय पार्वतीनन्दनाय च वज्रप्रहारचिह्नाय तस्मै सर्वात्मने नमः पम्पातीरविहाराय केसरीनन्दनाय च तप्त काञ्चन वर्णाय वीररूपाय ते नमः तप्त काञ्चन वीररूपाय ते नमः शक्तिं पाशं चकुन्तं परशुमपि हलन्तो मरं खेटकं वा शङ्खचक्रं त्रिशूलं मुसलमपि गदां पट्टसमुद्गरं च गाण्डीवं चारुपद्मं द्विजवभुजवरैकड्गमपाद्यदानं वन्देहं वायुसूनुं सुररिपुमधनं भक्तरक्षाधुरीणम् नमस्ते देवदेवेश नमस्ते राक्षसान्तका नमस्ते वा नराधीशा नमस्ते वायुनन्दना नमस्त्रिमूर्तिवपुषे वेदवेद्याय ते नमः विहाराय सहस्रभुजधारिणी सहस्रवनितालोलकपिरूपाय कपिरूपायते नमा शताननवधार्धाय पञ्चाननधराय च सुवर्चला कलत्राय तस्मै हनुमते नमा कर्कटीवधवेलायां षाडननाधराय च सर्वलोकहितार्धाय वायुपुत्राय ते नमा रामाङ्कमुद्राधाराय ब्रह्मलोकनिवासिने विंशद्भुजसमेताय तस्मै रुद्रत्मने नमः सर्वस्वतन्त्रदेवाय नानायुधराय च दिव्यमङ्गलरूपाय हनुमद्ब्रह्मणे नमः दुर्दण्डिबन्धमोक्षाय कालनेमिहराय च मयि रावणविनाशाय वज्रदेहाय ते नमः सर्वलोकप्रपूर्णाय भक्तानां हृन्निवासिने आर्तानां रक्षणाय वेदविजायते नमा सर्वमन्त्रस्वरूपाय सृष्टिस्थित्यन्तहेतवे नानावन्नधरायास्तु पापनाशायते नमा गङ्गातीरे विप्रमुख्य कपिलानुग्रहेच्छया चतुर्भुजावताराय भविष्यद्ब्रह्मणे नमः कौपीनकटिसूत्राय दिव्यायज्ञोपवीतिने पीताम्बरधरायास्तु कालरूपाय ते नमः यज्ञकर्ते यज्ञभोक्त्रे नानाविद्याविहारिणि त्रिमूर्तितेजोवपुषे दिव्यरूपायते दिव्यरूपाय ते, ते न मा कदलीफलहस्ताय हेयरम्भाविहारिणि भक्तोद्यानवसन्ताय सर्वभूतात्मने नमः वल्लरीर्ययुक्ताय सहस्रास्वरधाय च गुण्डाक्रियागीतगान चतुराय नमो नमः पञ्चाशद्वर्णरूपाय सूक्ष्मरूपाय विष्णवे नरवानरवेशाय बहुरूपायते नमः नमा वधवेणाय मष्टादशभुजात्मने ध्वजदत्तप्रसन्नाय अग्निगर्भायते नमः पृष्टोरोहविहाराय पार्वतीनन्दनाय च वज्रप्रहारचिह्नाय तस्मै सर्वात्मने नमः पम्पातीरविहाराय केसरीनन्दनाय च तप्तकाञ्चनवन्नाय वीररूपाय ते नमः तप्तकाञ्चनवर्णाय वीररूपाय ते शक्तिं पाशं चकुन्तं परशुमपि हलन्तो मरं खेटकं वा शङ्खचक्रं त्रिशूलं मुसलमपि गदां पट्टसमुद्गरं च गाण्डीवं चारुपद्मं द्विजवभुजवरैकड्गमपाद्यदानं वन्देहं वायुसूनुं सुररिपुमथनं भक्तरक्षाधुरीणम् नमस्ते देवदेवेश नमस्ते राक्षसान्तका नमस्ते वा न राधिशा नमस्ते वायुनन्दना नमस्त्रिमूर्तिवपुषे वेदवेद्याय ते नमः रेवानदीविहाराय सहस्रभुजधारिणी सहस्रवनितालोलाकपिरूपाय कपिरूपायते नमा शताननवधार्धाय पञ्चाननधराय च सुवर्चला कलत्राय तस्मै हनुमते नमः कर्कटीवधवेळायां षाडननाधराय च सर्वलोकहितार्थाय वायुपुत्राय ते नमः रामाङ्कमुद्राधाराय ब्रह्मलोकनिवासिने विंशद्भुजसमेताय तस्मै रुद्रत्मने नमः सर्वस्वतन्त्रदेवाय नानायुधराय च दिव्यमङ्गलरूपाय हनुमद्ब्रह्मणे नमः दुर्दण्डिबन्धमोक्षाय कालनेमिहराय च मैरावणविनाशाय रावणविनाशाय वज्रदेहाय ते नमः सर्वलोकप्रपूर्णाय भक्तानां हृन्निवासिने आर्तानां रक्षणाय वेदविजायते नमा सर्वमन्त्रस्वरूपाय सृष्टिस्थित्यन्तहेतवे हेतवे नानावन्नधरायास्तु पापनाशायते नमा गङ्गातीरे विप्रमुख्य कपिलानुग्रहेच्छया चतुर्भुजावताराय भविष्यद्ब्रह्मणे नमः कौपीनकटिसूत्राय दिव्यायज्ञोपवीतिने पीताम्बरधरायास्तु कालरूपायते नमा यज्ञकर्ते यज्ञभोक्त्रे नानाविद्याविहारिणि त्रिमूर्तितेजो वपुषे दिव्यरूपायते नमा कदलीफलहस्ताय हेयरम्भाविहारिणि भक्तोद्यानवसन्ताय सर्वभूतात्मने नमः वल्लीर्ययुक्ताय सहस्रास्वरधाय च गुण्डाक्रियागीतगान चतुराया नमो नमा पञ्चाशद्वर्णरूपाय सूक्ष्मरूपाय विष्णवे नरवानरवेशाय बहुरूपाय ते नमः लङ्किणी वधवेणाय मस्तादशभुजात्मने प्रसन्नाय अग्निगर्भाय ते नमः पार्वती पार्वतीनन्दनाय च वज्रप्रहारचिह्नाय तस्मै सर्वात्मने नमः पम्पातीरविहाराय केसरीनन्दनाय च तप्त काञ्चन वर्णाय वीररूपाय ते नमः तप्त काञ्चन वर्णाय वीररूपाय ते शक्तिं पाशं चकुन्तं परशुमपि हलन्तो मरं खेटकं वा शङ्खचक्रं त्रिशूलं मुसलमपि गदां पट्टसमुद्गरं च गाण्डीवं चारुपद्मं द्विजवभुजवरैकड्गमपाद्यदानं वन्देहं वायुसूनुं सुररिपुमधनं भक्तरक्षाधुरीणम्